भीमरूपी महारुद्रा वज्र हनुमान मारुति वनारी रामदूता प्रभञ्जना महाबली प्राणदाता सकला उठवी बले सौख्यकारी दुःखहारी दूत वैष्णव गायता दीननाथा हरिरूपा सुन्दरा जगदन्तरा पातालदेवता हन्ता भव्यसिन्दुरलेपना लोकनाथा जगन्नाथा प्राणनाथा पुरातना पुण्यवन्ता पुण्यशीला पावना परितोषका ध्वजाङ्गे उचली बाहो आवेशे लोटला पुढे कालाग्नि का रुद्राग्नि देखता कापती भै ब्रह्माण्डे माईली नेणो आवळे पंगती नेत्राग्नि चालिल्या ज्वाला भ्रुकुटी ताठिल्या बे पुच्छते मुरडिले माथा किरीटी कुण्डले बरी सुवर्णकटिका सोटी घण्टा किंकिणीनागरा ठकारे पर्वता ऐसा नेटका चडपत पाहता मूठे महाविद्युल्लते परी कोटि च कोटि उड्डाणे झेपावे उत्तरे कडे मन्द्राद्रिसारिखा द्रोणु क्रोधे उत्पाटिला बले आगुति नेला आला गेला मनोगति मनाशी टाकिले मागे गतिशि तुलना नसे अनुपासोनि ब्रह्माण्डा होत जातसे तयासि तुलना कैसी। मेरु मान्दार धाकुटे ब्रह्माण्डा भोवते वेढे वज्रपुच्छे कु शके तयासि तुलना कैचि ब्रह्माण्डी पाहता नसे देखिले डोळा सूर्य सूर्यमण्डला वाढता वाढता वाढे भेदिले शून्यमण्डला धनधान्य पशुवृद्धि पुत्रपौत्र समग्रही पावतीरूपविद्यादि स्तोत्रपाठे करुणीया भूतप्रेतसम्बन्धादि रोगव्याधि समस्त हि नासति तूटति चिन्ता आनन्दे भीमदर्शने हे धरा पंधरा श्लोकी लाभली शोभली बलि दृढदेहो संख्या चंद्रकला गुणे रामदासी अग्रगणु कपिकुलासि मण्डनू रामरूपी अंतरात्मा दर्शने दोष नासती इति संकट सङ्कटनिरसनम् मारुतिस्तोत्रम् सम्पूर्णम्